गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। श्रीमते रामानुजाय नमः। श्री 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 पर्वतविदवालय गुरुभ्यो नमः। श्री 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 भारद्वाज गुरुभ्यो नमः। श्री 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 त्रिदंडी श्रीमन्नारायण रामानुजतनीय स्वामी गुरुभ्यो नमः। ओम श्रीमते रामानुजाय नमः। ओम नमो वेंकटेशाय। తోన్కుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు వేద పఠనంలో భాగంగా ఈరోజు హరి ఓం కథమహామవృదత్కస్య హోతుర్యజ్ఞం జుషానో అభిసోమమోదః पिबन्नुशानो जुषमानो अन्दोववक्षरुष्वः शुचते धनाय ओस्य वीरासनमादमापसमानम् सुमतिलोको अस्याः कथस्य चित्रं चिकिते कदूदेवस्य समानस्य यज्ञो न शृणोति हूयमानमिन्द्रः कदा शून्नं नवसामस्य वेदाः का अस्य पूर्वीरुपमातयोः कथैनमाहो वपुरिञ्चरित्रे कदा सभादाशशमानो अस्य न शतमित्रविनन्दीध्यानः देवोपवन्न वेदामरुतानां नमो जगृह्वा अवियज्ञजोषत् कथा कतस्य उषसो व्युष्टो देवो मर्त्यस्य सख्यं जुजोषा कथा कतस्य सख्यं सखिभ्यो ये अस्मिन् कामं सुयुजं ततस्रेः। ॐ शान्ति शान्ति शान्तिः।